श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 40 सर्गः। अथ राजा समृद्धार्थः सुग्रीवः प्लवगेश्वरः उवाच नरशार्दूलं रामं परबलार्दनम्। आगता विनिविष्टाश्च बलिनः कामचारिणः वानरेन्द्रा महेन्द्राभाः ये मद्विषयवासिनः। तयिमे बहुविक्रान्तैः बलिभिर्भीमविक्रमैः आगता वानरा घोराः दैत्यदानवसन्निभाः। ख्यातकर्मापदानाश्च बलवन्तो जितक्लमाः पराक्रमेषु विख्याताः व्यवसायेषु चोत्तमाः। पृथिव्यम्बुचराराम नानानगनिवासिनः कोट्योघाश्च इमे प्राप्ताः वानरास्तव किङ्कराः। निदेशवर्तिनः सर्वे गुरुहिते स्थिताः अभिप्रेतमनुष्ठातुं तव शक्ष्यन्त्यरिन्दमा। तयिमे बहुसाहस्रैः अनेकैर्बहुविक्रमैः आगता वानरा घोराः दैत्यदानवसन्निभाः। यन्मन्यसे नरव्याघ्र प्राप्तकालं तदुच्यताम् तत्सैन्यं त्वद्वसे युक्तम् आज्ञापयितुमर्हसि। काममेवं विदं कार्यं विदितं मम तत्त्वतः तथापि तु यथा युक्तम् आज्ञापयितुमर्हसि। तथा ब्रुवाणं सुग्रीवं रामो दशरथात्मजः बाहुभ्यां सम्परिष्वज्य इदं वचनमब्रवीत्। ज्ञायतां सौम्य वैदेही यदि जीवति वा न वा स च देशो महाप्राज्ञा यस्मिन् वसति रावणः। अभिगम्य तु वैदेहीं निलयं रावणस्य च प्राप्तकालं विधास्यामि तस्मिन् काले सह त्वया। नाहमस्मिन् प्रभुः कार्ये वानरेन्द्र न लक्ष्मणः त्वमस्य हेतुः कार्यस्य प्रभुश्च प्लवगेश्वर। त्वमेवाज्ञापय विभो मम कार्यविनिश्चयम् त्वं हि जानासि यत्कार्यं मम वीर न संशयः। सुहृद्विनीतो विक्रान्तः प्राज्ञः कालविशेषवित् भवानस्मद्धिते युक्तः सुहृदाप्तोऽर्थवित्तमः। एवमुक्तस्तु सुग्रीवः विनतं नाम यूथपम् अब्रवीद्रामसान्निध्ये लक्ष्मणस्य च धीमतः शैलाभं मेघनिर्घोषम् ऊर्जितं प्लवगेश्वरम्। सोमसूर्यनिभैः सार्धं वानरैर्वानरोत्तमा देशकालनयैर्युक्तः विघ्नः कार्यविनिश्चये। वृतः शतसहस्रेण वानराणां तरस्विनाम् अधिगच्छ दिशं पूर्वां सशैलवनकाननाम्।
तत्र सीतां च वैदेहीं निलयं रावणस्य च मार्गध्वं गिरिदुर्गेषु वनेषु च नदीषु च नदीं भागीरथीं रम्यां सरयूं कौशिकीं तथा कालिन्दीं यमुनां रम्यां यामुनं च महागिरिं सरस्वतीं च सिन्धुं च शोणं मणिनिबोधकं महीं कालमहीं चापि शैलकाननशोभितां ब्रह्ममालान् विदेहांश्च मालवान् काशिकोसलान् मागधांश्च महाग्रामान् पुण्ड्रांस्त्वङ्गांस्तथैव च भूमिं च कोशकाराणां भूमिं च रजताकराम् सर्वं च तद्विचेतव्यं मृगयद्भिः ततस्ततः रामस्य दयितां भार्यां सीतां दशरथस्नुषाम् समुद्रमवगाढांश्च पर्वतान् पतनानि च मन्दरस्य च ये कोटिं संश्रिताः केचिदायताम् कर्णप्रावरणाश्चैव तथा चाप्योष्ठकर्णकाः घोरलोहमुखाश्चैव जवनाश्चैकपादकाः अक्षया बलवन्तश्च तथैव पुरुषादकाः किरातास्तीक्ष्णचूडाश्च हेमाभाः प्रियदर्शनाः अममीनाशनाश्चापि किराताद्वीपवासिनः अन्तर्जलचरा घोराः नरव्याघ्रा इति स्मृताः एतेषामाश्रयाः सर्वे विचेयाः काननौकसः गिरिभिर्ये च गम्यन्ते प्लवनेन प्लवेन च यत्नवन्तो यवद्वीपं सप्तराज्योपशोभितं सुवर्णरूप्यकद्वीपं सुवर्णाकरमण्डितं यवद्वीपमतिक्रम्य शिशिरो नाम पर्वतः दिवं स्पृशति शृङ्गेण देवदानवसेवितः एतेषां गिरिदुर्गेषु प्रपातेषु वनेषु च मार्गध्वं सहिताः सर्वे रामपत्नीं यशस्विनीम् ततो रक्तजलं प्राप्य शोणाख्यं शीघ्रवाहिनम् गत्वा पारं समुद्रस्य सिद्धचारणसेवितं तस्य तीर्थेषु रम्येषु विचित्रेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः ततः समुद्रद्वीपांश्च सुभीमान् द्रष्टुमर्हथ ऊर्मिमन्तं महारौद्रं क्रोशन्तमनिलोद्धतम् तत्रासुरा महाकायाः छायां गृह्णन्ति नित्यशः ब्रह्मणा समनुज्ञाताः दीर्घकालं बुभुक्षिताः तं कालमेघप्रतिमं महोरगनिषेवितम् अभिगम्य महानादं तीर्थेनैव महोदधिम् ततो रक्तजलं भीमं रोहितं नाम सागरं गत्वा प्रेक्ष्यथ तां चैव बृहतीं कूटशाल्मलीम् गृहं च वैनतेयस्य नानारत्नविभूषितं तत्र कैलाससङ्काशं विहितं विश्वकर्मणा
तत्र शैलनिभा भीमाः मन्देहा नाम राक्षसाः शैलशृङ्गेषु लम्बन्ते नानारूपा महाबलाः ते पतन्ति जले नित्यं सूर्यस्योदयनं प्रति अभितप्ता स्म सूर्येण लम्बन्ते स्म पुनः पुनः निहता ब्रह्मतेजोभिः अहन्यः निराक्षसाः ततः पाण्डुरमेघाभं क्षीरोदं नाम सागरं गत्वा द्रक्ष्यथ दुर्धर्षाः मुक्ताहारमिवोर्मिभिः तस्य मध्ये महान् श्वेतः वृषभो नाम पर्वतः दिव्यगन्धैः कुसुमितैः आचितैश्च नगैर्वृतः सरश्च राजतैः पद्मैः ज्वलितैर्हेमकेसरैः नाम्ना सुदर्शनं नाम राजहंसैः समाकुलम् विबुधाश्चारणा यक्षाः किन्नराश्चाप्सरोगणाः हृष्टाः समधिगच्छन्ति नलिनीं ताम्रिरंसवः क्षीरोदं समतिक्रम्य तदा द्रक्ष्यथ वानराः जलोदं सागरं शीघ्रं सर्वभूतभयावहम् तत्र तत्कोपजं तेजः कृतं हयमुखं महत् अस्याहुस्तन्महावेगम् ओदनं सचराचरम् तत्र विक्रोशतां नादः भूतानां सागरौकसां श्रूयते चासमर्थानां दृष्ट्वा तद्वडवामुखम् स्वादूदस्योत्तरे तीरे योजनानि त्रयोदश जातरूपशिलो नाम सुमहान् कनकप्रभः तत्र चन्द्रप्रतीकाशं पन्नगं धरणीधरं पद्मपत्रविशालाक्षं ततो द्रक्ष्यथ वानराः आसीनं पर्वतस्याग्रे सर्वदेव नमस्कृतं सहस्रशिरसं देवम् अनन्तं नीलवाससम् त्रिशिराः काञ्चनः केतुः तालस्तस्य महात्मनः स्थापितः पर्वतस्याग्रे विराजति स वेदिकः पूर्वस्यां दिशि निर्माणं कृतं तत्त्रिदशेश्वरैः ततः परं हेममयः श्रीमानुदयपर्वतः तस्य कोटिर्दिवं स्पृष्ट्वा शतयोजनमायता जातरूपमयी दिव्या विराजति स वेदिका सालैस्तालैस्तमालैश्च कर्णिकारैश्च पुष्पितैः जातरूपमयैर्दिव्यैः शोभते सूर्यसन्निभैः तत्र योजनविस्तारम् उच्छ्रितं दशयोजनं शृङ्गं सौमनसं नाम जातरूपमयं ध्रुवम् तत्र पूर्वं पदं कृत्वा पुरा विष्णुः त्रिविक्रमे
द्वितीयं शिखरे मेरोः चकार पुरुषोत्तमः। उत्तरेण परिक्रम्य जम्बूद्वीपं दिवाकरः दृश्यो भवति भूयिष्ठं शिखरं तन्महोच्छ्रयम्। तत्र वैखानसा नाम वालखिल्या महर्षयः प्रकाशमाना दृश्यन्ते सूर्यवर्णास्तपस्विनः। अयं सुदर्शनो द्वीपः पुरो यस्य प्रकाशते यस्मिंस्तेजश्च चक्षुश्च सर्वप्राणभृतामपि। शैलस्य तस्य पृष्ठेषु कन्दरेषु वनेषु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः। काञ्चनस्य च शैलस्य सूर्यस्य च महात्मनः आविष्टा तेजसा सन्ध्या पूर्वा रक्ता प्रकाशते। पूर्वमेतत्कृतं द्वारं पृथिव्या भुवनस्य च सूर्यस्योदयनं चैव पूर्वा ह्येषादिगुच्यते। तस्य शैलस्य पृष्ठेषु निर्झरेषु गुहासु च रावणः सह वैदेह्या मार्गितव्यः ततस्ततः। ततः परमगम्या स्यात् दिक्पूर्वा त्रिदशावृता रहिता चन्द्रसूर्याभ्याम् अदृश्या तमसावृता। शैलेषु तेषु सर्वेषु कन्दरेषु नदीषु च ये च नोक्ता मयोद्देशाः विचेया तेषु जानकी। एतावद्वानरैः शक्यं गन्तुं वानरपुङ्गवाः अभास्करममर्यादं न जानीमः ततः परम्। अभिगम्य तु वैदेहीं निलयं रावणस्य च मासे पूर्णे निवर्तध्वम् उदयं प्राप्य पर्वतम्। ऊर्ध्वं मासान्नवस्तव्यम् वसन् वध्यो भवेन्मम सिद्धार्थाः सन्निवर्तध्वम् अधिगम्य च मैथिलीम्। महेन्द्रकान्तां वनषण्डमण्डिताम् दिशं चरित्वा निपुणेन वानराः अवाप्य सीतां रघुवंशजप्रियां ततो निवृत्ताः सुखिनो भविष्यथा। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 40 सर्गः।